ॐ ग्लौं गं गणपतये नमः श्रीगुरुभ्यो नमः सन्तानगणपतिस्तोत्रं नमोऽस्तु गणनाथाय सिद्धिबुद्धियुताय च सर्वप्रदाय देवाय पुत्रवृद्धिप्रदाय च गुरुदराय गुरवे गोप्त्रे गुह्यासिताय ते गोप्याय गोपिताशेषभुवनाय चिदात्मने विश्वमूलाय भव्याय विश्वसृष्टिकराय ते नमो नमस्ते सत्याय सत्यपूर्णाय सुण्डिने एकदन्ताय शुद्धाय सुमुखाय नमो नमः प्रपन्नजनपालाय प्रणतार्तिविनाशिने शरणं भव देवेश सन्ततिं सुदृढा कुरु भविष्यन्ति च ये पुत्रा मत्कुले गणनायका ते सर्वे तव पूजार्थं मतः पुत्रप्रदमिदं स्तोत्रं सर्वसिद्धिप्रदायकम् इति सन्तानगणपतिस्तोत्रं सम्पूर्णम्